प्रतिबन्धकतावच्छिन्नविषयितायां सत्यन्तार्थघटकप्रतिपद्यतानिरूपिता प्रतिबन्धकतानिरूपिता उभयविधा अवच्छेदकत्वस्य विवक्षणेन वृत्तित्वं तादात्म्यसम्बन्धावच्छिन्नत्वाभाववतो इत्यत्र तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपिता तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिमद्वृत्तित्वे सत्प्रतिपक्षोन्नायके अतिव्याप्तिर्वारिता। परन्तु एवं रीत्या निवेशे सति तत्रैव स्थले तादात्म्यसम्बन्धावच्छिन्नत्व तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्ति उभयवद्वृत्तित्वे अतिव्याप्तिर्भवति। यतो हि तादृश उभयवद्वृत्तित्वविषयितायां सत्यन्तार्थघटकप्रतिपद्यतानिरूपितप्रतिबन्धकतानिरूपितम् उभयविधमपि अवच्छेदकत्वमस्ति। यतो हि सा उभयवद्वृत्तित्वविषयिता बाधविषयितात्मिका अस्ति इति कृत्वा तस्यां विषयितायां नाम तादृश उभयवद्वृत्तित्वविषयिता सामान्ये एव प्रकृतानुमितित्वव्यापकप्रतिपद्यतानिरूपिताया प्रतिबन्धकता तदवच्छेदकत्वं स्वरूपसम्बन्धरूपं भवति। प्रकृतानुमितित्वव्यापकप्रतिपद्यता इत्युक्ते अत्र भवति वृत्तित्वे तादात्म्यसम्बन्धावच्छिन्नत्वाभाववैशिष्ट्यावगाहिबुद्धित्वावच्छिन्नप्रतिपद्यता तन्निरूपिताया प्रतिबन्धकता इत्युक्ते वृत्तित्वे तादात्म्यसम्बन्धावच्छिन्नत्ववैशिष्ट्यावगाहि निश्चयत्वावच्छिन्ना प्रतिबन्धकता सैवात्रा सत्यन्तार्थघटकप्रतिबन्धकतापदेन गृह्यते। सा च प्रतिबन्धकता विरोध्यनुमिति निरूपित यत्किञ्चिज्जनकता व्यापिकापि भवति। विरोध्यनुमिति निरूपित यत्किञ्चिज्जनकतापदेन गृह्यमाणा जनकता इत्युक्ते एतादृश सत्प्रतिपक्षोन्नायकनिश्चयनिष्ठा जनकता नाम तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिमद्वृत्तित्वम् इत्याकारकनिश्चयनिष्ठा तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यानुमिति निरूपिता जनकता। तस्मिन् निश्चये नियमेन बाधस्य अवगाहनात् तादृश जनकता व्यापकत्वं बाधनिश्चयत्वावच्छिन्नप्रतिबन्धकतायां सम्भवति। इत्थञ्च तथाविधजनकता व्यापकीभूता प्रकृतानुमितित्वव्यापकप्रतिपद्यतानिरूपिता च या प्रतिबन्धकता इत्युक्ते वृत्तित्वे तादात्म्यसम्बन्धावच्छिन्नत्ववैशिष्ट्यावगाहि निश्चयत्वावच्छिन्ना प्रतिबन्धकता। अग्रे तादृशबाधनिश्चयत्वावच्छिन्नप्रतिबन्धकता निरूपितं स्वरूपसम्बन्धरूप अवच्छेदकत्वम् अस्ति तादात्म्यसम्बन्धावच्छिन्नवृत्तित्वविषयिता सामान्ये। एवमेव तादात्म्यसम्बन्धावच्छिन्नत्व तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्ति उभयवद्वृत्तित्वविषयितायामपि। यतः एतादृश उभयवद्वृत्तित्वविषयितापि तादात्म्यसम्बन्धावच्छिन्नवृत्तित्वविषयितात्मिकैवेति कृत्वा एतादृश उभयवद्वृत्तित्वविषयिता सामान्ये तादृशबाधनिश्चयत्वावच्छिन्नप्रतिबन्धकतानिरूपितं स्वरूपसम्बन्धरूपमवच्छेदकत्वमस्ति। किञ्च अनतिरिक्तवृत्तित्वरूपमपि तादृशप्रतिबन्धकता अवच्छेदकत्वम् अक्षतम्। इत्थञ्च अधुना यद्रूपावच्छिन्नविषयिता पदेन तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्ति तादात्म्यसम्बन्धावच्छिन्नत्व उभयवद्वृत्तित्वस्य ग्रहणसम्भवात् तदवच्छिन्ने अतिव्याप्तिर्भवत्येव। अत्र एका आशंका भवति। विशिष्टान्तराघटितत्वदलेनैव अस्मिन् उभयवद्वृत्तित्वे अतिव्याप्तिवारणं सम्भवति खलु इति। यतो हि अत्र घटकीभूतम् एकं विशिष्टमस्ति तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिमद्वृत्तित्वम् सत्प्रतिपक्षोन्नायकस्वरूपमेव अत्र विशिष्टान्तरं भवितुमर्हति। यतो हि इदम् उन्नायकस्वरूपमिति कृत्वा एतादृश विशिष्टीयविषयितायां विरोध्यनुमिति जनकतावच्छेदकत्वं तावत् अक्षतमेव। प्रकृतानुमिति प्रतिबन्धकतावच्छेदकत्वं कथमित्युक्ते एतद्विषयिता अन्तःपातिनी भवति बाधविषयिता इति कृत्वा अस्यां विषयितायाम् उन्नायकविषयितायां
प्रकृतानुमिति प्रतिबन्धकतावच्छेदकत्वमपि अस्ति। इत्थञ्च प्रकृतानुमिति प्रतिबन्धकतावच्छेदकत्वा विरोध्यनुमिति जनकतावच्छेदकत्वा एतदुभयघटितं विशिष्टान्तरत्वमपि सम्भवत्येव तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिमद्वृत्तित्वे। एवं सति एतादृशविशिष्टान्तरेण घटितत्वात् उभयवद्वृत्तित्वे कथमतिव्याप्तिः इति। परन्तु विशिष्टान्तराघटितत्वशरीरे यत् प्रकृतानुमिति प्रतिबन्धकतावच्छेदकत्वं निविशिष्टितं तत्र अवच्छेदकत्वम् अनतिरिक्तवृत्तित्वरूपमिव स्वरूपसम्बन्धरूपमपि निवेशनीयमेव। अन्यथा अत्रैव स्थले तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यस्य प्रतिहेतुतायां यः सत्प्रतिपक्षः तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यव्यापक तादात्म्यसम्बन्धावच्छिन्नत्व समानाधिकरण तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यवद्वृत्तित्वम् इति तस्मिन् सत्प्रतिपक्षे अव्याप्तिः स्यात्। अत्र तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यस्य प्रतिहेतुत्वं तावत् तादात्म्यसम्बन्धेनैव। इत्थञ्च अस्मिन् सत्प्रतिपक्षे सामानाधिकरण्या घटकतया प्रविष्टं भवति तादात्म्यसम्बन्धावच्छिन्नवृत्तित्वम्। इत्थञ्च बाधः अत्र घटको वर्तते। ततश्च एतादृश सत्प्रतिपक्षस्य विशिष्टान्तर अघटितत्वं न सम्भवति। कुतो न सम्भवति इत्युक्ते अत्र तादृशं विशिष्टान्तरं घटकीभूतं वर्तते तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यवद्वृत्तित्वमिति। तथाविधविशिष्टीयविषयिता नाम तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यवद्वृत्तित्वविषयिता तावत् प्रकृतानुमिति प्रतिबन्धकता अनतिरिक्तवृत्तिर्भवति। यथा तादृशविशिष्टविषयिता अन्तःपातिनी भवति बाधविषयिता। किञ्च सा विशिष्टीयविषयिता प्रकृतानुमिति विरोध्यनुमिति जनकता अनतिरिक्तवृत्तिरपि भवति। यतः सा भवति तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यवद्वृत्तित्वविषयितात्मिका। नाम साध्याभावव्याप्यव्याप्यवत् पक्षविषयितात्मिका अस्ति इति कृत्वा तस्याः विषयितायाः प्रकृतानुमिति प्रतिबन्धकता अनतिरिक्तवृत्तित्वात् एवं प्रकृतानुमिति विरोध्यनुमिति जनकता अनतिरिक्तवृत्तित्वात् सैव विशिष्टान्तरविषयितापदेन धर्तुं शक्यते। ततश्च विशिष्टान्तरपदेन लभ्यत्वे तद्व्यक्ति तादात्म्यसम्बन्धावच्छिन्नवृत्तित्ववत् तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यवद्वृत्तित्वस्य तदघटितत्वं न सम्भवति तद्घटितस्य सत्प्रतिपक्षस्य इति कृत्वा अस्मिन् बाधघटितसत्प्रतिपक्षे अव्याप्तिः स्यात्। तद्वारणार्थं तत्र विशिष्टान्तरत्वशरीरे प्रविष्टं यत् प्रतिबन्धकता अवच्छेदकत्वं तत् न केवलम् अनतिरिक्तवृत्तित्वरूपम् अपि तु स्वरूपसम्बन्धरूपमपि इत्यपि विवक्षणीयम्। एवं सति अत्र विशिष्टान्तरविषयितापदेन गृहीताया तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यव्याप्यवद् वृत्तित्वविषयिता तत्र प्रकृतानुमिति प्रतिबन्धकता निरूपित स्वरूपसम्बन्धरूपावच्छेदकत्वं नास्ति इति कृत्वा सा अधुना विशिष्टान्तरविषयितापदेन धर्तुं न शक्यते इति तद्घटिते सत्प्रतिपक्षे नाव्याप्तिः। एवञ्च सति प्रकृते तादात्म्यसम्बन्धावच्छिन्नत्व तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्ति उभयवद्वृत्तित्वे विशिष्टान्तर अघटितत्वदलं सम्भवत्येव। यतो हि अत्र विशिष्टान्तरपदेन धर्तव्यमिति आशङ्कितमासीत्। किमित्युक्ते तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिमद्वृत्तित्वम्। परन्तु तादृश तद्व्यक्तिमद्वृत्तित्वविषयितायां प्रकृतानुमिति प्रतिबन्धकता निरूपित उभयविध अवच्छेदकता घटित विशिष्टान्तरत्वं न सम्भवति। यतो हि
तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिमद्वृत्तित्वविषयितायां प्रकृतबाधनिश्चयनिष्ठप्रतिबन्धकता निरूपित अनतिरिक्तवृत्तित्वरूपावच्छेदकत्वस्य सत्त्वेपि स्वरूपसम्बन्धरूपावच्छेदकत्वं नास्ति तस्याः विषयितायाः बाधविषयिता अनात्मकत्वात्। इत्थञ्च अधुना विशिष्टान्तरविषयितापदेन इयम् उन्नायिकविषयिता धर्तुं न शक्यते इति कृत्वा तादात्म्यसम्बन्धावच्छिन्नत्वा तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्ति उभयवद्वृत्तित्वे विशिष्टान्तर अघटितत्वदलस्यापि अक्षतत्वात् अतिव्याप्तिः दुर्वारैव। इमाम् अतिव्याप्तिं वारयितुम् एवम् उच्यते। स्वावच्छिन्न अनिरूपित यत्किंचित् विषयकत्व अव्यापकत्वं जनकतायां निवेशनीयमिति। प्रकृते तावत् तादात्म्यसम्बन्धावच्छिन्नत्व तादात्म्यसम्बन्धेन तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन् निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्ति उभयवत् वृत्तित्वरूपे अलक्ष्ये अतिव्याप्तिः उक्ता। तत्र तावत् तादृश रूपावच्छिन्न अनिरूपिता यत्किंचित् विषयिता इत्यनेन तादात्म्यसम्बन्धेन तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्न वृत्तितावत् तद्व्यक्तिमद्वृत्तित्व विषयिता स्वीक्रियते। तादृश विषयकत्व अव्यापकत्वं विरोध्यन्मिति जनकतायां नास्ति इति नातिव्याप्तिः। एवमेव वन्यभाव व्याप्य उभयवद्धृदेपि तादृश यत्किंचित् विषयता पदेन वन्यभाव व्याप्यवद्धृद विषयिता स्वीकरणे तादृश विषयिता व्यापकत्वमेव विरोध्यन्मिति जनकतायामस्ति इति नातिव्याप्तिः। तथैव जलव्यापक वन्यभावकालीन जल वन्यभाव व्याप्य उभयवद्धृदेपि नातिव्याप्तिः। तथा च इदं लक्षणं निर्दुष्टमेव। यद्यपि एतादृश विशिष्टान्तरविषयिता अव्यापकत्वविशेषणनिवेशनेन तादात्म्यसम्बन्धावच्छिन्नत्वात् तद्व्यक्तिव्यापक तादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्ति उभयवद्वृत्तित्वे अतिव्याप्तिः वार्यते। परन्तु एवं रीत्या विशिष्टान्तरविषयिता अव्यापकत्वस्य निवेशे विरोध्यनमिति जनकतायां व्यापकता घटित सत्प्रतिपक्षमात्रे अव्याप्तिर्भवति। व्यापकता घटित सत्प्रतिपक्षज्ञानस्य अनुगतरूपेण जनकता स्वीकारात्। तथा हि ह्रदो वन्यमान् इत्यत्र जलव्यापकवन्यभावसमानाधिकरणजलवान्ध्रतः शैवालव्यापकवन्यभावसमानाधिकरणशैवालवान्ध्रतः इत्यादि निश्चयानाम् अनुगतरूपेण जनकता स्वीकृता अस्ति लाघवात्। तच्च रूपं पूर्वोक्तरीत्या किञ्चिद्धर्मविशिष्टविषयिता निरूपित ह्रदत्वावच्छिन्नविशेष्यताकनिश्चयत्वम् इति। एवञ्च जलव्यापकवन्यभावसमानाधिकरणजलवद्रदत्वावच्छिन्ननिरूपकताकविषयितायां विशेष्यदलम् उपपादनीयं चेत् तत्र जनकतापदेन ग्राह्या इयमेव अनुगतरूपावच्छिन्ना जलव्यापकवन्यभावसमानाधिकरणजलवान्ध्रतः इत्याकारक प्रकृतसत्प्रतिपक्षनिश्चयनिष्ठा जनकता। परन्तु सा जनकता धर्तुं न शक्यते तत्र विशिष्टान्तरविषयिता अव्यापकत्वस्य विरहात्। नाम स्वावच्छिन्न अभिषेकप्रतीतिविषयितावच्छेदक किञ्चिद्रूपावच्छिन्ननिरूपकताकविषयिता व्यापकत्वमेव अस्ति। स्वपदेन जलव्यापकवन्यभावसमानाधिकरणजलवद्रदत्वस्य परिग्रहे स्वावच्छिन्न अभिषेकप्रतीतिविषयितावच्छेदक किञ्चिद्रूपं शैवालव्यापकवन्यभावसमानाधिकरणशैवालवद्रदत्वम् तदवच्छिन्ननिरूपकताकविषयिता व्यापिकैव भवति। गृहीत किञ्चिद्धर्मविशिष्टविषयता निरूपित ह्रदत्वावच्छिन्नविशेष्यताकनिश्चयत्वरूप
अनुगतजन्मावच्छिन्ना जनकता इत्थञ्च स्वावच्छिन्नाभिषेकप्रतीतिविषयतावच्छेदिक किञ्चिद्रूपावच्छिन्ननिरूपकताकविषयिता अव्यापकजनकतापदेन इयं प्रकृतसत्प्रतिपक्षनिश्चयीयजनकताया जनकता धर्तुं न शक्यते इति कृत्वा अत्र अव्याप्तिरेव। अत्र पुनः एका आशंका भवेत्। यतोहि स्वावच्छिन्नाभिषेकप्रतीतिविषयतावच्छेदिक किञ्चिद्रूपावच्छिन्ननिरूपकताकविषयिता अव्यापकत्वं नाम किं वक्तव्यं? तादृशविषयिता समानाधिकरण अत्यन्ताभावप्रतियोगित्वम् इत्येव। इत्थञ्च स्वावच्छिन्नाभिषेकप्रतीतिविषयतावच्छेदिक किञ्चिद्रूपपदेन घटवद्भूतलत्वादेः परिग्रहे तदवच्छिन्ननिरूपकताकविषयिता समानाधिकरण अत्यन्ताभावप्रतियोगित्वं निरुक्ता अनुगतधर्मावच्छिन्नजनकतायां सम्भवत्येव। इत्थञ्च कथं तत्र व्यापकताघटितसत्प्रतिपक्षस्य असङ्ग्रहः इति। परन्तु अत्र एतादृशस्य विशिष्टान्तरविषयिता अव्यापकत्वस्य निवेशने प्रयोजनमेव नास्ति। यतः एतादृशविशिष्टान्तरविषयिता अव्यापकत्वं निवेशितमासीत् पूर्वं तादृश उभयपद्वृत्तित्वे अतिव्याप्तिवारणाय। परन्तु तत्रापि विशिष्टान्तरविषयितापदेन घटवद्भूतलविषयितामादाय तत्समानाधिकरण अत्यन्ताभाव प्रतियोगित्वं तत्र उन्नायकनिश्चयनिष्ठ जनकतायाम् उपपादयितुं शक्यमेव। अतः अत्र अव्यापकत्वपदेन एतादृश यथाश्रुतार्थः न विवक्षणीयः, अपि तु व्यापकतासम्बन्धेन तादृश विशिष्टान्तरविषयिता विशिष्टान्यत्वमित्येव वक्तव्यम्। एवं सति तत्र उन्नायकनिश्चयनिष्ठाया जनकता तस्यां जनकतायां विशिष्टान्तरविषयिता विशिष्टत्वमेव अस्ति व्यापकता सम्बन्धेन। यतः तत्र विशिष्टान्तरविषयिता इत्युक्ते उन्नायकविषयिता गृह्यते, केवल उन्नायकविषयिता। तद्व्यक्तिव्यापकतादात्म्यसम्बन्धावच्छिन्नत्वव्याप्यवन्निरूपित तादात्म्यसम्बन्धावच्छिन्नवृत्तितावत् तद्व्यक्तिमद्वृत्तित्वविषयिता। तादृशविषयिता वैशिष्ट्यं व्यापकतासम्बन्धे नास्ति, सत्प्रतिभ तादृश उन्नायकनिश्चयीयजनकतायामिति कृत्वा विशिष्टान्यत्वं नास्ति इति तत्र अतिव्याप्तिवारणं सम्भवति। इत्थञ्च अव्यापकत्वं नाम व्यापकतासम्बन्धेन तादृशविषयिता विशिष्टान्यत्वमित्येव विवक्षणीयम्। एवञ्च सति प्रकृते सत्प्रतिपक्षे व्यापकताघटिते अव्याप्तिः दुर्वारीव। यथा अत्रापि अधुना विशिष्टान्तरविषयितापदेन गृह्यते शैवालव्यापकवन्यभावसमानाधिकरण शैवालवद्रदविषयिता। व्यापकतासम्बन्धेन तद्विशिष्टत्वमेव अस्ति प्रकृतसत्प्रतिपक्षनिश्चयनिष्ठजनकतायां, न तु विशिष्टान्यत्वम् इति। अत्र व्यापकताघटितसत्प्रतिपक्षे व्याप्तिः दुर्वारैव। व्यापकताघटितसत्प्रतिपक्षे अव्याप्तिः चोदिता, इयम् अव्याप्तिः वार्यते। स्वावच्छिन्न अविषयकप्रतीतिविषयतावच्छेदक यत्किञ्चित् रूपावच्छिन्नविषयकत्व अव्यापकत्वनिवेशे अयं दोषः उक्तः। परन्तु एवम् उच्यते, स्वावच्छिन्न विषयकत्व अव्यापकविषयताशून्यज्ञानीया या विशिष्टान्तरविषयिता तदव्यापकत्वं जनकतायां निवेश्यते। पूर्वं दोषः आपादितः जनकतायाः ऐक्येन स्वावच्छिन्न अविषयकप्रतीतिविषयतावच्छेदकं यत्किञ्चित् रूपम् इत्यनेन शैवालव्यापकवन्यभावसमानाधिकरण शैवालवद्धृतत्वाख्यं रूपं स्वीकृतं। तदवच्छिन्नविषयकत्व अव्यापकत्वं जनकतायां नास्ति इति उक्तम्। परन्तु इदानीं शैवालव्यापकवन्यभावसमानाधिकरण शैवालवद्धृतत्वावच्छिन्नविषयकत्वं स्वीकर्तुमेव न शक्यते। एवं परिष्कारः क्रियते। स्वावच्छिन्नविषयकत्व अव्यापकविषयताशून्यज्ञानीया या विशिष्टान्तरविषयिता इति। शैवालव्यापकवन्यभावसमानाधिकरण शैवालवद्धृतत्वावच्छिन्नविषयिता यद्यपि विशिष्टान्तरविषयिता भवति, तथापि अव्यापकविषयताशून्यज्ञानीया नास्ति। जलव्यापकवन्यभावसमानाधिकरण जलवद्धृतत्वावच्छिन्नविषयकत्व अव्यापकविषयितायाः एव शैवालव्यापकवन्यभावसमानाधिकरण शैवालवान् हृद इति ज्ञाने सत्वात्
तच्छून्यज्ञानीय शैवालव्यापकवन्यभावसमानाधिकरण शैवालवधृतत्वावच्छिन्नविषयिता न भवति इति कृत्वा तद्व्यापकत्वं जनकतायाम् अस्ति चेदपि न क्षतिः एवञ्च व्यापकता घटितसत्प्रतिपक्षे नाव्याप्तिः। व्यापकता घटित सत्प्रतिपक्षे अव्याप्तेः वारणेऽपि अधुना हृदो वन्यमान् इत्यत्र सत्प्रतिपक्षोन्नायके अतिव्याप्तिः। तत्र हि हृदानुयोगिकस्वरूपसम्बन्धेन वन्यभावव्यापकं यत् जलव्यापकवन्यभावसमानाधिकरणजलं तत्समानाधिकरणवन्यभाववद्रतः सत्प्रतिपक्षोन्नायकः। तत्र च वन्यभाववद्रतः बाधः घटको अस्ति। इत्थञ्च बाधघटितत्वात् अस्य सत्प्रतिपक्षोन्नायकस्य एतदीयविषयितायां प्रकृतानमिति प्रतिबन्धकतावच्छेदकत्वं सम्भवति। एतद्विषयिता सामान्येऽपि प्रकृतानमिति प्रतिबन्धकता अवच्छेदकत्वं तदपि स्वरूपसम्बन्धरूपम् अनतिरिक्तवृत्तित्वरूपम् उभयमपि सम्भवति अस्याः सत्प्रतिपक्षोन्नायकविषयितायाः वन्यभाववद्रतविषयितात्मकत्वात्। वन्यभाववद्रतस्य च अत्र बाधत्वात्। यद्यपि अत्र घटकीभूतः बाधः इत्युक्ते स्वरूपसम्बन्धेन वन्यभाववद्रतो न अपि तु हृदानुयोगिकस्वरूपसम्बन्धेन वन्यभाववद्रतः इत्येव वक्तव्यं। यतः वन्यभावव्यापकं यत् जलव्यापकवन्यभावसमानाधिकरणजलम् इत्यस्ति। शुद्धस्वरूपसम्बन्धेन वन्यभावं प्रति व्यापकत्वं तथाविधजलस्य न सम्भवति। अतः अत्र हृदानुयोगिकस्वरूपसम्बन्धेन वन्यभावं प्रति व्यापकत्वमिति वक्तव्यं तथाविधजलस्य। एवं सति हृदानुयोगिकस्वरूपसम्बन्धेन वन्यभावस्य हृदे एव विद्यमानत्वात् तत्र च संयोगसम्बन्धेन जलव्यापकवन्यभावसमानाधिकरणजलस्य विद्यमानत्वात् व्यापकत्वं घटते। इत्थञ्च अत्र घटकीभूतः वन्यभाववद्रतः इत्युक्ते हृदानुयोगिकस्वरूपसम्बन्धेन वन्यभाववद्रतः न तु शुद्धस्वरूपसम्बन्धेन। तथापि अस्य निश्चयस्य हृदे वन्यवैशिष्ट्यावगाहिबुद्धिं प्रति प्रतिबन्धकत्वम् अस्ति इति कृत्वा अस्य बाधरूपत्वं स्वीकर्तव्यमेव। अतः प्रकृतानमितित्वव्यापकप्रतिपद्यतानिरूपितप्रतिबन्धकतापदेन एतादृशबाधनिश्चयनिष्ठा प्रतिबन्धकता गृह्यते। तादृशबाधनिश्चयत्वावच्छिन्ना प्रतिबन्धकता अवच्छेदकत्वम् अनतिरिक्तवृत्तित्वरूपं स्वरूपसम्बन्धरूपम् उभयविधमपि अवच्छेदकत्वमस्ति। तादृश वन्यभाववद्रतविषयितायाम् एवं वन्यभाववद्रतविषयितात्मक वन्यभावव्यापक जलव्यापकवन्यभावसमानाधिकरणजलसमानाधिकरण वन्यभाववद्रतविषयितायाम् इति सत्यं तदलम् आयातम्। अस्याम् उन्नायकविषयितायां विशेष्यदलमपि आयाति। यतो हि अयम् उन्नायकः अस्ति अतः अस्य विरोध्यनमिति जनकत्वं सम्भवति। अत्र विरोध्यनमिति पदेन गृह्यते हृदः वन्यभावव्याप्यवान् इत्याकारिकानुमितिः। तादृशानुमितिनिरूपितजनकत्वमस्ति वन्यभावव्यापकजलव्यापकवन्यभावसमानाधिकरणजलसमानाधिकरणवन्यभाववान् इत्याकारकस्य निश्चयस्य। तादृशनिश्चयनिष्ठाया जनकता सा जनकता अव्यापकविषयिता शून्य विशिष्टान्तरविषयिता अव्यापिका च भवति। यतो हि स्वपदेन वन्यभावव्यापक जलव्यापकवन्यभावसमानाधिकरणजलसमानाधिकरणवन्यभाववद्रतत्वस्य परिग्रहे तादृशस्वावच्छिन्नविषयिता अव्यापकविषयिता शून्यज्ञानीया स्वावच्छिन्न अभिषेकप्रतीतिविषयितावच्छेदक किञ्चिद्रूपावच्छिन्ननिरूपकदायकविषयिता इत्युक्ते घटवद्भूतलादिविषयिता तादृशविषयिता विशिष्टत्वम् अस्यां जनकतायां नास्ति। इत्थञ्च तादृशविशिष्टान्तरविषयिता अव्यापकत्वं नाम विशिष्टान्तरविषयिता विशिष्टान्यत्वम् अस्यां जनकतायां वर्तते इति कृत्वा इयं जनकता अधुना लक्षणघटिका भवति। तथाविधजनकता अवच्छेदकत्वम् अनतिरिक्तवृत्तित्वरूपं वर्तते वन्यभावव्यापक जलव्यापकवन्यभावसमानाधिकरणजलसमानाधिकरण वन्यभाववद्रतविषयितायामिति तन्निरूपके उक्त उन्नायके अतिव्याप्तिः।
इमाम् अतिव्याप्तिं वारयितुं सत्यन्तघटकप्रतिबन्धकतायां स्वावच्छिन्न अनिरूपितविशिष्टविषयित्व अव्यापकत्वं निवेश्यते। वन्यभावव्यापकं यत् जलव्यापकवन्यभावसमानाधिकरणजलं तत्समानाधिकरणवन्यभाववद्धदात्मके सप्रतिपक्षोन्नायके या अतिव्याप्तिः उक्ता सा अतिव्याप्तिः न भवति। इदानीं तत्र हृदये वन्यवैशिष्ट्यावगाहि बुद्धित्वावच्छिन्नप्रतिबद्धता निरूपितप्रतिबन्धकता तदभाववत्ता निश्चयविधया हृदः वन्यभाववान् इति निश्चये अस्ति। एवञ्च बाधनिश्चयीयप्रतिबन्धकतामादाय दोषः उक्तः। तस्यां प्रतिबन्धकतायां स्वावच्छिन्न अनिरूपितविशिष्टविषयित्व व्यापकत्वमेव अस्ति, न तु अव्यापकत्वं। स्वम् उन्नायकत्वं वन्यभावव्यापकजलव्यापकवन्यभावसमानाधिकरणजल समानाधिकरणवन्यभाववद्धतत्वं तदवच्छिन्न अनिरूपिता विशिष्टविषयिता वन्यभाववद्धतत्वावच्छिन्न निरूपकताकविषयिता तद्व्यापकत्वमेव बाधप्रतिबन्धकतायाम् अस्ति इति अव्यापकत्वं नास्ति इति नातिव्याप्तिः। एवमेव वन्यभाव व्याप्य उभयवद्धतेऽपि नातिव्याप्तिः। एवञ्च इदं लक्षणं निर्दोषमेव। अधुना सत्यन्तघटकप्रतिबन्धकतायां विशिष्टान्तरविषयिता अव्यापकत्वं निवेशितमस्ति। तेन उन्नायके प्रसक्ता अतिव्याप्तिर्वारिता, परन्तु अधुना व्यापकता घटित सत्प्रतिपक्षमात्रे अव्याप्तिः अनुगतप्रतिबन्धकता स्वीकारात्। तथा हि हृदो वन्यमान् इत्यत्र जलव्यापकवन्यभावसमानाधिकरणजलवद्हृदे समन्वयार्थं तन्निश्चयनिष्ठा प्रतिबन्धकता ग्राह्या भवति। सा च प्रतिबन्धकता पूर्वोक्तरीत्या वन्यभावत्वावच्छिन्नविशेष्यता विशिष्टनिश्चयत्वात्मक अनुगतरूपावच्छिन्ना भवति। तस्याञ्च प्रतिबन्धकतायां स्वावच्छिन्नानिरूपितविशिष्टविषयिता अव्यापकत्वं नास्ति। स्वं जलव्यापकवन्यभावसमानाधिकरणजलवद्हृदत्वं स्वावच्छिन्नानिरूपिता विशिष्टविषयिता इत्युक्ते शैवालव्यापकवन्यभावसमानाधिकरणशैवालवद्हृदविषयिता भवति। तथाविध विशिष्टान्तरविषयिता व्यापकत्वमेव अस्ति गृहीता अनुगतधर्मावच्छिन्नप्रतिबन्धकतायां। यतो हि शैवालव्यापकवन्यभावसमानाधिकरणशैवालवान्ध्रधा इति निश्चये विद्यमानाया प्रतिबन्धकता सैव प्रतिबन्धकता स्वीकृता अस्ति जलव्यापकवन्यभावसमानाधिकरणजलवान्ध्रधा इत्याकारकनिश्चये। अतः तथाविध शैवालवद्हृदविषयिता अधिकरणे शैवालव्यापकवन्यभावसमानाधिकरणशैवालवान्ध्रधा इत्याकारकनिश्चये अस्त्येव इयं जलव्यापकवन्यभावसमानाधिकरणजलवान्ध्रधा इत्याकारकनिश्चयनिष्ठा वन्यभावत्वावच्छिन्नविशेष्यता विशिष्टनिश्चयत्वावच्छिन्ना प्रतिबन्धकता इति। तस्यां प्रतिबन्धकतायां विशिष्टान्तरविषयिता व्यापकत्वस्यैव सत्त्वे तदव्यापकत्वं न सम्भवति। अत्रापि तादृशविशिष्टान्तरविषयिता अव्यापकत्वं नाम व्यापकतासम्बन्धेन तादृशविशिष्टान्तरविषयिता विशिष्टान्यत्वमित्येव वक्तव्यं। तथा सत्येव पूर्वोक्त उन्नायकातिव्याप्तेः वारणसम्भवात्। एवञ्च सति अत्र व्यापकतासम्बन्धेन तादृशशैवालवद्हृदविषयिता विशिष्टत्वमेवास्ति प्रतिबन्धकतायामिति, विशिष्टान्यत्वं नास्ति इति। अस्याः प्रतिबन्धकतायाः लक्षणघटकत्वासम्भवात् व्यापकता घटित सत्प्रतिपक्षमात्रे अव्याप्तिप्रसङ्गः। व्यापकता घटित सत्प्रतिपक्षमात्रे अव्याप्तिः अव्यापकविषयता शून्यत्वं निवेश्य वार्यते। स्वावच्छिन्न विषयकत्व अव्यापकविषयता शून्यज्ञानीया या स्वावच्छिन्न अनिरूपिता विशिष्टविषयिता तदव्यापकत्वं प्रतिबन्धकतायां निवेश्यते। जलव्यापकवन्यभावसमानाधिकरणजलवद्हृदः व्यापकता घटित सत्प्रतिपक्षः। जलव्यापकवन्यभावसमानाधिकरणजलवद्हृदत्वं स्वपदेन स्वीक्रियते चेत् स्वावच्छिन्नविषयकत्व अव्यापकविषयता कालीनत्वविषयता तच्छून्यज्ञानीया विशिष्टविषयिता इत्यनेन जलव्यापकवन्यभावकालीनजलवद्हृदविषयिता स्वीकर्तुं न शक्यते इति कृत्वा स्वावच्छिन्नविषयकत्व अव्यापकविषयता शून्यज्ञानीया
या स्वावच्छिन्न अनिरूपित विषयिता विशिष्ट विषयिता जलव्यापक वन्यभाव कालीन जलवद्धृत विषयिता न भवति इति कृत्वा तद्व्यापकत्वस्य प्रतिबन्धकतायां सत्त्वेपि न क्षतिः तथा च जलव्यापक वन्यभाव समानाधिकरण जलवद्धृते लक्षणसमन्वयः भवत्येव। भवतु व्यापकता घटित सत्प्रतिपक्षे लक्षणसमन्वयः परन्तु क्वचित् सत्प्रतिपक्ष विशेषे अव्याप्तिर्भवत्येव। घटः गगनाभाववदभाववत्कालीन गगनवान् इत्यत्र व्यापकता घटित सत्प्रतिपक्षो भवति अभावव्यापक गगनाभाववदभाववत्कालीन गगनाभाव समानाधिकरण अभाववद् घटः। अत्र अधुना अव्याप्तिः। अत्र सत्प्रतिपक्षनिश्चयस्य नाम अभावव्यापक गगनाभाववदभाववत्कालीन गगनाभाव समानाधिकरण अभाववान् घटः इत्याकारकस्य घटः तादृश गगनवान् इत्याकारिकां प्रकृतानुमितिं प्रति प्रतिबन्धकत्वमस्ति। परन्तु तादृश प्रकृतानुमितिनिरूपिता प्रतिबन्धकतायाः उपपादनार्थम् अभावविशिष्टव्यापक तादृश साध्याभावनिश्चय वैशिष्ट्यघटितधर्मावच्छिन्ना प्रतिबन्धकता एका न स्वीकर्तव्या भवति अपितु अभाववान् गगनाभाववान् अभाववांश्च घटः इत्याकारक निश्चय विशिष्ट निश्चयत्वावच्छिन्नाया प्रतिबन्धकता अवश्यं स्वीकर्तव्या अस्ति। तयैव प्रतिबन्धकतया निर्वाहो भवति। अभाववान् गगनाभाववान् अभाववांश्च घटः इत्याकारक निश्चयदशायां घटे तादृश गगनवत्ता बुद्धिः नोदेति इति कृत्वा घटे तादृश गगनवत्ता बुद्धिं प्रति एतादृश निश्चय विशिष्ट निश्चयत्वेन प्रतिबन्धकत्वं तु आवश्यकमेव। सा च प्रतिबन्धकता अभाववद् गगनाभाववद् विषयक निश्चय विशिष्ट अभाववद् घट विषयक निश्चयत्वावच्छिन्ना। तच्च प्रतिबन्धकतावच्छेदकं रूपम् अस्मिन् सत्प्रतिपक्ष निश्चयेऽपि वर्तते अभावव्यापक गगनाभाववदभाववत्कालीन गगनाभाव समानाधिकरण अभाववान् घटः इत्याकारक निश्चये। यतो हि अत्रापि अभावव्यापक गगनाभाववदभाववत्कालीने इत्यत्र अभाववत्वावच्छेदेन गगनाभाववत्वम् अवगाह्यते। किञ्च अग्रे तादृश गगनाभावसमानाधिकरण अभाववान् घटः इत्यत्र अभाववत्वं भासते पक्षे घटे। अतः अस्य सत्प्रतिपक्षनिश्चयस्य अभाववत्वावच्छेदेन गगनाभाव अवगाही यः निश्चयः तद्विशिष्टो यः अभाववत्वावगाही घटे तादृशनिश्चयत्वेनैव प्रतिबन्धकत्वं सम्भवति इति कृत्वा तदपेक्षया अतिरिक्ता अभावव्यापकता विषयता घटितधर्मावच्छिन्ना प्रतिबन्धकता नैव स्वीक्रियते। इत्थञ्च अधुना एतादृश सत्प्रतिपक्षविषयितायां सत्यन्तदलम् अनुपपन्नं भवति। यतो हि अत्र सत्यन्तदलघटकप्रतिबन्धकतापदेन गृह्यमाणाया प्रतिबन्धकता अभाववान् गगनाभाववान् अभाववांश्च घटः इत्याकारक निश्चयविशिष्टनिश्चयत्वावच्छिन्ना प्रतिबन्धकता तस्यां प्रतिबन्धकतायां स्वावच्छिन्न अनिरूपिता स्वावच्छिन्नविषयिता अव्यापकविषयिता शून्यज्ञानीय विशिष्टान्तरविषयिता अव्यापकत्वं नास्ति। अपितु तथाविधविशिष्टान्तरविषयिता व्यापकत्वमेव। तथाविधविशिष्टान्तरविषयितापदेन गृह्यमाणा विषयिता इत्युक्ते गगनाभाववदभाववत्कालीन गगनाभावसमानाधिकरण अभाववद् घटविषयिता तद्विशिष्टत्वमेवास्ति व्यापकतासम्बन्धेन अस्यां प्रतिबन्धकतायां न तु तदन्यत्वम् इति कृत्वा अस्मिन् सत्प्रतिपक्षे अव्याप्तिः। इयम् अव्याप्तिः न सम्भवति यतः अभावव्यापक गगनाभावद अभावत्कालीन गगनाभाव समानाधिकरण अभावद् घटः सत्प्रतिपक्षे एव नास्ति। यतः अयं सामान्यलक्षण अनाक्रान्तः। सामान्यलक्षणेऽपि विशिष्टान्तराघटितत्वम् अस्ति। हेत्वाभास सामान्यलक्षणे स्वावच्छिन्न अनिरूपित विशिष्ट विषयत्व अव्यापकत्वं विशिष्टान्तराघटितत्व स्थाने परिष्कृततया निवेशितम् अस्ति। स्वावच्छिन्न अनिरूपित विशिष्ट विषयत्व अव्यापकत्वं यदि विशिष्टान्तराघटितत्वं तत्र
प्रकृते अभाव व्यापक गगनाभाववत् अभाववत् कालीन गगनाभाव समानाधिकरण अभाववत् घटः तादृश विशिष्टान्तरा घटितः न भवति। पूर्वोक्तरीत्या अभाववान् गगनाभाववान् अभाववांश्च घटः इति निश्चय वैशिष्ट्यावच्छिन्ना प्रतिबन्धकता या भवति सा विशिष्टान्तर विषयित्व व्यापिकैव भवति इति कृत्वा सामान्य लक्षणाक्रान्ततैव अस्य विशिष्टस्य नास्ति। एवम् अत्र वदन्ति कल्पानुसारेणापि सामान्य लक्षणाक्रान्तत्वं नास्ति इति हेत्वाभास सामान्य लक्षणाक्रान्तत्वमेव यदि यस्य नास्ति तस्य सत्प्रतिपक्ष लक्षण लक्ष्यत्वं कथं भवति। एवञ्च अत्र अव्याप्तिशङ्कैव नास्ति इति प्रथमतः उक्तम्। यदि कश्चित् एवं ब्रूते प्रतिबन्धकता अत्र द्विविधा अभाववान् गगनाभाववान् अभाववांश्च घटः इति निश्चय वैशिष्ट्यावच्छिन्ना एका प्रतिबन्धकता। अपरा च प्रतिबन्धकता प्रमेयत्व व्यापकः गगनाभाववद् अभाववत् कालीन गगनाभावः प्रमेयत्वांश्च घटः। एवं अभाव व्यापकः तादृश गगनाभावः प्रमेयत्व अभाववांश्च घटः इति निश्चयानाम् एकरूपेण प्रतिबन्धकता स्वीक्रियते। सा च प्रतिबन्धकता अभाववान् गगनाभाववान् अभाववांश्च घटः इति निश्चय विशिष्ट निश्चयत्वावच्छिन्न प्रतिबन्धकतातः अन्या। तस्यां प्रतिबन्धकतायां स्वावच्छिन्न अनिरूपित विशिष्ट विषयित्व अव्यापकत्वं संभवति। एवञ्च सामान्य लक्षणाक्रान्तत्वम् अस्य सत्प्रतिपक्षस्य संभवत्येव। एवमेव अत्र वदन्ति कल्पीयं लक्षणमपि अत्र संभवति। कथमिति चेत् विशिष्टान्तर विषयत्व अप्रयोज्य स्वविषयता प्रयोज्य अभाव प्रयोजक अधिकरणताकत्वम् इति तत्र लक्षणे निवेशितम् अस्ति। अभावाधिकरणतायां स्वविषयता प्रयोज्यत्वं विशिष्टान्तर विषयित्व अप्रयोज्यत्वञ्च यत् निवेशितं तद् उभयमपि प्रकृते आगच्छति। पक्षे साध्य वैशिष्ट्यावगाहित्वाभावाधिकरणतायाम् इति कृत्वा अत्र वदन्ति कल्पानुसारेणापि अस्य लक्षणस्य समन्वयः भवति। एवञ्च हेत्वाभास सामान्य लक्षणाक्रान्तत्वं यदि सत्प्रतिपक्षस्य अस्य भवति चेत् सत्प्रतिपक्षलक्षणं यदि न संभवति तर्हि अव्याप्तिरेव किल इति पूर्वपक्षे उच्यते। यथा हेत्वाभास सामान्य लक्षणाक्रान्तत्वं भवता प्रतिबन्धकतान्तरं स्वीकृत्य उपपादितं तथा सत्प्रतिपक्ष लक्षणाक्रान्तत्वमपि अन्यां प्रतिबन्धकताम् आश्रित्य उपपादयितुं शक्नुमः। तथा च अस्मिन् लक्षणे कोऽपि दोषः नास्ति। नापि वन्यभाव व्याप्य उभयवद्धृदेपि अतिव्याप्तिरिति सत्प्रतिपक्ष विभाजक लक्षणस्य निर्दुष्टत्वमेव इति अत्र निगमनं क्रियते। भवतु प्रतिबन्धकता घटितस्य सत्प्रतिपक्ष विभाजक लक्षणस्य ह्रदो वन्यमान् इत्यत्र वन्यभाव व्याप्य उभयवद्धृदे अतिव्याप्ति वारणम्। तथापि निष्कृष्टं लक्षणं तु भवति प्रतिबन्धकता अघटितं तत्तु आश्रयणीयमेव भवति। अन्यथा वन्यभाववान् ह्रदो वन्यमान् इत्यत्र वन्यभाव व्याप्यवद्धृदे सत्प्रतिपक्षे अव्याप्ति स्यात् लक्षणघटका प्रकृत अनुमितेरेव अप्रसिद्धेः। तञ्च निष्कृष्टं प्रतिबन्धकता अघटितं लक्षणान्तरम् आश्रयणीयमेव भवति। तच्च लक्षणम् इत्थम्। यद्रूपावच्छिन्नविषयिताशालिनिश्चय अव्यवहितोत्तर अनुमितित्वव्यापकः पक्षधर्मिक पक्षतावच्छेदक वैशिष्ट्य अवगाहित्वाभावः विरोधिविषयता प्रयुक्तः तद्रूपावच्छिन्न अन्यत्वे सति। यद्रूपावच्छिन्नविषयिताशालिनिश्चय अव्यवहितोत्तर अनुमितित्वव्यापकः साध्यधर्मिक साध्यतावच्छेदक वैशिष्ट्य अवगाहित्वाभावः विरोधिविषयता प्रयुक्तः तद्रूपावच्छिन्न अन्यत्वे सति। यद्रूपावच्छिन्नविषयिताशालिनिश्चय अव्यवहितोत्तर अनुमितित्वव्यापकः
विशिष्टपक्षधर्मिक विशिष्टसाध्यवैशिष्ट्य अवगाहित्वाभावः विरोधिविषयता प्रयुक्तः तद्रूपावच्छिन्नत्वे सति यद्रूपावच्छिन्नविषयिताशालिनिश्चय अव्यवहितोत्तर अनुमितित्वव्यापकः विशिष्टपक्षधर्मिक विशिष्टसाध्यवैशिष्ट्यावगाहित्वाभावः तद्रूपावच्छिन्ननिरूपकताकविषयित्वावच्छिन्न अनुमितिनिष्ठजन्यतानिरूपितजनकतावच्छेदिका यद्रूपावच्छिन्ननिरूपकताकविषयिता तद्रूपावच्छिन्नत्वम् इति। एतादृशस्य प्रतिबन्धकता अघटितस्य सत्प्रतिपक्षविभाजकलक्षणस्य वन्यभावव्याप्य उभयवद्रते अतिव्याप्तिः दुर्वारेव। अत्र वन्यभावव्याप्य उभयवद्रतत्वं यद्रूपपदग्राह्यं भवति। यतो हि वन्यभावव्याप्य उभयवद्रतत्वावच्छिन्ननिरूपकताकविषयिताशालि निश्चयाव्यवहितोत्तरं हरदे वन्यवैशिष्ट्यावगाहिनी अनुमितिः नोदेतीति कृत्वा तादृश उभयवद्रतत्वावच्छिन्ननिरूपकताकविषयिताशालि निश्चयाव्यवहितोत्तर अनुमितित्वव्यापकः भवति हरदतन्मिका वन्यवैशिष्ट्यावगाहित्वाभावः। किञ्च सः अभावः विरोधिविषयता प्रयुक्तः। अतः उभयवद्रतत्वावच्छिन्नत्वं भवत्येव इति कृत्वा तत्र सत्यं तदलम् आयाति, पुनः विशेष्यदलमपि आयाति। यतो हि तत्र विशेष्यदले प्रथम यद्रूपपदेन गृह्यते वन्यभाववद्रतत्वं। वन्यभाववद्रतत्वावच्छिन्नविषयिताशालि निश्चयाव्यवहितोत्तरजायमान अनुमितित्वव्यापको भवति हरदतन्मिकवन्यवैशिष्ट्यावगाहित्वाभावः विरोधिविषयिता प्रयुक्तः इति। तञ्च तत्र प्रथमयद्रूपपदेन वन्यभाववद्रतत्वस्य परिग्रहे तादृशवन्यभाववद्रतत्वावच्छिन्ननिरूपकताकविषयित्वावच्छिन्ना अनुमितिनिष्ठाजन्यता इत्युक्ते हृदः वन्यभाववान् इत्याकारक अनुमितिनिष्ठाजन्यता भवति। परन्तु एवमेव वन्यभावव्याप्यवद्रतत्वावच्छिन्ननिरूपकताकविषयित्वावच्छिन्ना जन्यतापि भवति। यतो हि वन्यभावव्याप्यवद्रतत्वमपि अत्र यद्रूपपदेन धर्तुं शक्यते। यतो हि वन्यभावव्याप्यवद्रतत्वावच्छिन्ननिरूपकताकविषयिताशालि निश्चयाव्यवहितोत्तरानुमितित्वव्यापकत्वं हरदतन्मिकवन्यवैशिष्ट्यावगाहित्वाभावे अस्ति। स च अभावः विरोधिविषयिता प्रयुक्तश्च। इत्थञ्च अत्र यद्रूपपदेन वन्यभावव्याप्यवद्रतत्वस्यापि धर्तुं शक्यत्वात् अग्रे तदवच्छिन्ननिरूपकताकविषयित्वावच्छिन्नाया अनुमितिनिष्ठाजन्यता इत्युक्ते हृदः वन्यभावव्याप्यवान् इत्याकारक अनुमितिनिष्ठाजन्यता। तादृशजन्यता निरूपिता या जनकता नाम हरदः वन्यभावव्याप्यवान् इत्याकारकनिष्ठा जनकता तदवच्छेदकत्वमस्ति वन्यभावव्याप्यवद्रतत्वावच्छिन्ननिरूपकताकविषयितायाम्। इत्येवं रीत्या दलद्वयमपि आयातम्। अस्य च विशिष्टस्य उभयवद्रतात्मकस्य साध्याप्रसिद्धि अनात्मकत्वात् पक्षाप्रसिद्धि अनात्मकत्वात् अवशिष्टदलद्वयमपि अत्र आयाति इति कृत्वा अस्मिन् उभयवद्रते निष्कृष्टसत्प्रतिपक्षविभाजकलक्षणस्य अतिव्याप्तिस्तु दुरुद्धरैव। इदानीम् अत्र वदन्ति कल्पानुसारेण एवम् अतिव्याप्तिवारणं क्रियते। विशिष्टान्तरविषयित्व अप्रयोज्य स्वविषयता प्रयोज्य पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावाधिकरणताकत्वम् अत्र निवेश्यते। इदम् अतिरिक्तं दलम्। हृदो वह्निमान् इत्यत्र वन्यभावव्याप्य उभयवद्हृदे नातिव्याप्तिः। तत्र विशिष्टान्तरविषयित्व अप्रयोज्यत्वस्य पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायाम् अभावात् विशिष्टान्तरविषयिता पदेन वन्यभाववद्हृदविषयिता स्वीक्रियते। तथा च पूर्वोक्त अतिव्याप्तिः नास्ति। अत्र शङ्क्यते स्वविषयता प्रयोज्यत्वं यदि अत्र निवेशितं तर्हि सत्यन्तं व्यर्थम्। सत्यन्तं हि सत्प्रतिपक्ष उन्नायके अतिव्याप्तिवारणार्थं निवेशितं वर्तते। सत्प्रतिपक्ष उन्नायक विषयितायाः पक्षे साध्य वैशिष्ट्यावगाहित्वा भावाधिकरणतां प्रति
प्रयोजकत्वाभावादेव वारणसम्भवे सत्यन्तम् अधिकतया किमर्थं निवेशनीयमिति पूर्वपक्षः। तत्र समाधानम् उच्यते सत्यन्तं तावत् उन्नायके अतिव्याप्तिवारणार्थमेव भवति। वन्यभावव्याप्यव्याप्यवान् वन्यभाववान् वन्यभावव्याप्यव्याप्यवांश्च हृदः इति निश्चयविशिष्टनिश्चयस्य प्रतिबन्धकत्वं स्वीक्रियते। तथा च वन्यभावव्याप्यव्याप्यवद्धृतविषयितायाः अपि प्रयोजकत्वम् अस्त्येव। एवञ्च विरोधिविषयितापदेन वन्यभावव्याप्यव्याप्यवद्धृतविषयितामादाय तस्मिन् वन्यभावव्याप्यव्याप्यवद्धृते अतिव्याप्तिवारणार्थं सत्यन्तं निवेश्यते। सत्यन्ते निवेशिते हि वन्यभावव्याप्यव्याप्यवद्धृतविषयितायाः वन्यभावव्याप्यव्याप्यवान् वन्यभाववान् इति निश्चयकालीन निश्चयीयाः प्रयोजकत्वसत्त्वेपि तादृश अनुमिति सामान्ये उभयाभाव प्रयोजकत्वं नास्ति। केवलं हृदः वन्यभाव व्याप्यव्याप्यवान् इति निश्चयीया या तादृशी विषयिता तस्याः पक्षे साध्य वैशिष्ट्यावगाहित्वा भावं प्रति अप्रयोजकत्वात्। एवञ्च सत्यन्तदलं सार्थकम्। तदुपरि शङ्क्यते विशिष्टान्तर विषयित्व अप्रयोज्यत्वम् इति दलं भवता निवेशितम्। अत्र तेनैव वन्यभाव व्याप्यव्याप्यवद्धृतः वारयितुं शक्यते। कथमिति चेत् वन्यभाव व्याप्यव्याप्यवद्धृत विषयिता स्वविषयिता पदेन स्वीक्रियते। विशिष्टान्तर विषयिता पदेन वन्यभाववद्धृत विषयिता स्वीक्रियते। तत्प्रयोज्यत्वमेव अस्ति किल। एवञ्च एतद्दल अनाक्रान्तत्वेनैव अतिव्याप्तिवारणसम्भवे सत्यन्तदलं सप्रतिपक्ष उन्नायकवारणार्थं किमर्थम् इति शङ्का। तत्र उच्यते अस्माभिः विशिष्टान्तरपदेन तादृशं विशिष्टान्तरं स्वीक्रियते। तादृशम् इत्यस्य सत्प्रतिपक्षलक्षणाक्रान्तम् इत्यर्थः। वन्यभाववद्धृतो वा वन्यभावव्याप्यव्याप्यवद्धृतो वा न सत्प्रतिपक्षलक्षणाक्रान्तः। एवञ्च वन्यभाववद्धृतरूपविशिष्टान्तरं स्वीकर्तुं न शक्यते इति कृत्वा सार्थकमेव सत्यन्तम्। वन्यभाव वन्यभावव्याप्यव्याप्य उभयवद्धृते अतिव्याप्तेः वारणार्थं विशिष्टान्तर अघटितत्वदलमेव वर्तते इत्युक्तम्। यतो हि अत्र निष्कृष्टलक्षणे निवेश्यते विशिष्टान्तराघटितत्वं दलं विशिष्टान्तरविषयित्वाप्रयोज्य स्वविषयिताप्रयोज्य पक्षधर्मकसाध्यवैशिष्ट्यावगाहित्वाभावाधिकरणताकत्वरूपम् इत्युक्तम्। परन्तु अत्र विशिष्टान्तरविषयितापदेन का विवक्षिता अस्ति इति केवलं स्वावच्छिन्नाविषयकप्रतीतिविषयितावच्छेदक किञ्चिद्रूपावच्छिन्ननिरूपकताकविषयिती वा विशिष्टान्तरविषयितापदेन विवक्षिता तर्हि असम्भव एव। यतो हि समन्वयार्थं स्वावच्छिन्ननिरूपकताकविषयिता प्रयोज्या इत्यत्र स्वपदेन धर्तव्यं भवति वन्यभावव्याप्यवद्धृतत्वं। तादृशवन्यभावव्याप्यवद्धृतत्वावच्छिन्ननिरूपकताकविषयिता प्रयोज्या या हरदधर्मिकवन्यवैशिष्ट्यावगाहित्वाभावाधिकरणता तस्याम् अधिकरणतायां स्वावच्छिन्नाविषयकप्रतीतिविषयितावच्छेदक किञ्चिद्रूपावच्छिन्ननिरूपकताकाया विषयिता नाम एतादृशवन्यभावव्याप्यवद्धृतविषयिता अन्तः पाति। वन्यत्वावच्छिन्नविषयिता अभावत्वाद्यवच्छिन्ननिरूपकताकविषयिता तादृशविशिष्टान्तरविषयिता प्रयोज्यत्वमेव अस्ति। इत्थञ्च सर्वत्र तत्तत्सत्प्रतिपक्षविषयिता प्रयोज्य अधिकरणतायां तत्तत्सत्प्रतिपक्षविषयिता अन्तः पाति एकदेशविषयिता प्रयोज्यत्वस्यैव सत्त्वेन विशिष्टान्तरविषयिता अप्रयोज्यत्वं सत्प्रतिपक्षविषयिता प्रयोज्याधिकरणतायां नैव घटते इति असम्भवप्रसक्तिः। यदि तो विशिष्टान्तरविषयितापदेन स्वावच्छिन्नाविषयकप्रतीतिविषयितावच्छेदक
यद्रूपावच्छिन्न निरूपकताक विषयिताशालि निश्चय अव्यवहितोत्तर अनमितित्व व्यापकः पक्षधर्मिक साध्य वैशिष्ट्य अवगाहित्वाभावः तद्रूपावच्छिन्न निरूपकताक विषयितेव यदि विवक्ष्यते तर्हि एकदेश विषयितां विशिष्टान्तर विषयितापदेनादाय प्रसक्ता संभवः वारयितुं शक्यः यतो हि तत्र वन्यत्वाद्यवच्छिन्न विषयिता वा अथवा अभावत्वाद्यवच्छिन्न निरूपकताक विषयिता वा अधुना तादृश विशिष्टान्तर विषयितापदेन धर्तुं न शक्यते तादृश वन्यत्वाद्यवच्छिन्न निरूपकताक विषयिताशालि निश्चयाव्यवहितोत्तरानुमितित्व व्यापकत्वस्य पक्षधर्मिक साध्य वैशिष्ट्य अवगाहित्वाभावे विरहात् परन्तु एतावन्मात्र निवेशे बाधगणित सत्प्रतिपक्षे अव्याप्तिः तत्र तथाविध विशिष्टान्तरतावच्छेदकं रूपं लभ्यते समानाधिकरणजलवद्रतत्वं रथः समानाधिकरणजलाभाववान् इत्यत्र जलस्य प्रतिहेतुतायाम् उक्तः सत्प्रतिपक्षः जलव्यापक समानाधिकरणजलवद्रतः इति तत्र घटकः भवति बाधः समानाधिकरणजलवद्रतः समानाधिकरणजलवद्रतत्वमेव अधुना विशिष्टान्तरतावच्छेदकं रूपं भवति तदवच्छिन्न निरूपकताक विषयिता प्रयोज्यत्वमेव अस्ति स्वविषयिता प्रयोज्यायां नाम सत्प्रतिपक्ष विषयिता प्रयोज्यायां पक्षधर्मिक साध्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायामिति तस्मिन् बाधगणित सत्प्रतिपक्षे अव्याप्ति प्रसंगः तद्वारणार्थं विरोध्यनमिति जनकतावच्छेदकत्वं निवेशनीयं भवति यदि केवलं विरोध्यनमिति जनकतावच्छेदकत्वं निवेश्यते तर्हि अत्र बाधगणित सत्प्रतिपक्षे अव्याप्तेर्वारणं सम्भवति बाधविषयितायाः विशिष्टान्तरविषयितापदेन धर्तुमशक्यत्वात् परन्तु पूर्वोक्तरीत्यैव हरदो वन्यमान् इत्यत्र वन्यभावव्याप्यव्याप्यस्य प्रतिहेतुतायां वन्यभावव्याप्यव्याप्यव्यापक वन्यभाव समानाधिकरण वन्यभावव्याप्यव्याप्यवद्रते सत्प्रतिपक्षे वन्यभावव्याप्यव्याप्यवद्रतरूप विशिष्टान्तरघटितत्वस्यैव सत्त्वात् तत्र व्याप्तिप्रसङ्गः इत्यतः पर्यवसाने तदुभयमपि निवेशनीयं भवति यद्रूपावच्छिन्न निरूपकताक विषयिताशालि निश्चयाव्यवहितोत्तरानुमितित्व व्यापकः प्रकृतपक्षधर्मिक साध्यवैशिष्ट्यावगाहित्वाभावः तद्रूपावच्छिन्नत्वमिति एवं प्रकृतानमिति विरोध्यनमिति जनकतावच्छेदकत्वमपि तथाविधतलद्वयस्यापि निवेशे सति प्रकृते वन्यभावव्याप्य उभयवद्रते कथं विशिष्टान्तराघटितत्वदलेन अतिव्याप्तिवारणं यतो हि तत्र तथाविध विशिष्टान्तरविषयितापदेन केवल वन्यभाववद्रतविषयिता धर्तुं न शक्यते नापि वन्यभावव्याप्यव्याप्यवद्रतविषयिता धर्तुं शक्यते इति कथम् अनेन विशिष्टान्तराघटितत्वदलेन उभयवद्रते अतिव्याप्तिवारणं सम्भवति अत्र विशिष्टान्तरविषयित्व अप्रयोज्यत्वम् इत्यस्य विशिष्टान्तरविषयितानिष्ठ प्रयोजकता निरूपित प्रयोज्यत्वाभावः इत्यर्थः अत्र प्रश्नः आगतः वन्यभावव्याप्य उभयवद्रते अतिव्याप्तिः इति विशिष्टान्तरपदेन तादृशं विशिष्टान्तरं स्वीक्रियते चेत् अत्र वन्यभावव्याप्य उभयवद्रते तादृशं किमपि विशिष्टं न घटकमिति कृत्वा तादृशविशिष्टान्तरविषयित्व अप्रयोज्यत्वं पक्षे साध्यवैशिष्ट्यावगाहित्वाभावाधिकरणतायाम् आगतमिति अतिव्याप्तिः उक्ता तद्वारणार्थम् एवं कर्तव्यं विशिष्टान्तरपदेन सत्यन्ताश्रय एव विवक्षितः नाम यद्रूपावच्छिन्न विषयताशालि निश्चय अव्यवहितोत्तर अनुमिति सामान्ये विरोधि विषयिता प्रयुक्तः पक्षधर्मिक साध्य वैशिष्ट्यावगाहित्वाभावः तद्रूपावच्छिन्न अघटितत्वम् इत्येव तत्र निवेशनीयम् एवञ्चेत् बाधघटित सप्रतिपक्षे अव्याप्तिः आशंकिता सा अव्याप्तिः एवं वारणीया सा अव्याप्तिः कथमासीत् इति चेत् बाधस्तावत् तादृशः विशिष्टः भवति हृदः समानाधिकरण जलाभावान् इत्यत्र जलव्यापक समानाधिकरण जलवद्धृतः बाधघटित सप्रतिपक्षः
स च समानाधिकरण जलवद्धृत रूप बाध घटितः स च बाधः सत्यन्ताश्रयः भवति इति कृत्वा अव्याप्तिः अत्र आशङ्किता ताम् अव्याप्तिं वारयितुं प्रकारान्तरम् उच्यते विशिष्टान्तर विषयतानिष्ठ प्रयोजकतायां प्रयोजकता विशिष्टान्यत्वं निवेश्यते प्रयोजकता वैशिष्ट्यञ्च स्वप्रयोज्य अधिकरणतानिष्ठ भेद प्रतियोगिता नवच्छेदकत्व स्वानवच्छेदकावच्छिन्नत्व उभय संबंधेन प्रथम संबंधस्तावत् व्यापकत्व पर्यवसायि द्वितीय संबंधस्तावत् स्वानवच्छेदक अवच्छिन्नत्व रूपः बाध घटित सत्प्रतिपक्ष स्थले स्वपदेन सत्प्रतिपक्ष विषयतानिष्ठ प्रयोजकता स्वीक्रियते चेत् तादृश प्रयोजकतावच्छेदकं सत्प्रतिपक्ष विषयतात्वम् अनवच्छेदकं बाध विषयतात्वं तदवच्छिन्नत्वं बाध विषयतानिष्ठ प्रयोजकतायाम् अस्ति इति एकः सम्बन्धः आगतः द्वितीयः सम्बन्धः स्वप्रयोज्य अधिकरणतानिष्ठ भेद प्रतियोगिता अनवच्छेदकत्व रूपः व्यापकत्व पर्यवसायि तत्र व्यापकता घटक संबंधः स्वनिरूपित प्रयोज्यतावत्व रूपः नाम एवं समन्वयः सत्प्रतिपक्ष विषयतानिष्ठ प्रयोजकता निरूपित प्रयोज्यतावती या अधिकरणता सा अधिकरणता बाध विषयतानिष्ठ प्रयोजकता निरूपित प्रयोज्यतावती भवति नाम सत्प्रतिपक्ष विषयतानिष्ठ प्रयोजकता निरूपित प्रयोज्यतावत्याम् अधिकरणतायां बाध विषयता तावत् स्वनिरूपित प्रयोज्यतावत्व संबंधेन अस्ति अतः सा प्रयोजकता बाध विषयतानिष्ठ प्रयोजकता तादृश अधिकरणता निष्ठ भेद प्रतियोगिता अनवच्छेदिका भवति इति कृत्वा प्रयोजकता विशिष्टत्वमेव अनेन संबंधद्वयेन बाध विषयतानिष्ठ प्रयोजकतायाम् आगतमिति इति विशिष्टान्यत्वं नागतमिति कृत्वा विशिष्टान्या या विशिष्टान्तर विषयतानिष्ठ प्रयोजकता तन्निरूपित प्रयोज्यता शून्यत्वस्य पक्षे साध्य वैशिष्ट्यावगाहित्वा भावाधिकरणतायां वर्तमानत्वात् बाधघटित सत्प्रतिपक्षे नाव्याप्तिः नापि वन्यभाव व्याप्य व्याप्य उभयोर्ध्रदे अतिव्याप्तिः तस्य वन्यभावोद्धृत रूप विशिष्टान्तर घटितत्वात् इति बाधघटित सत्प्रतिपक्षे अव्याप्तिवारणाय विशिष्टान्तर आघटितत्वदले विशिष्टान्तर विषयितानिष्ठ प्रयोजकतायां प्रयोजकता विशिष्टान्यत्वं निवेश्यते इत्युक्तम् परन्तु प्रयोजकता विशिष्टान्यत्वदल निवेशे किञ्चित् बाधकं वर्तते किं बाधकम् इत्युक्ते वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जलाभाव वह्नि उभयवान् इत्यत्र वन्यभाव व्याप्य व्याप्यं यतो जलव्यापक वन्यभावकालीन जलं तद्वद्रदात्मके बाधे अतिव्याप्तिः यद्यपि अयं बाधस्वरूपः अस्ति बाधस्वरूपत्वात् तस्य उन्नायक अनात्मकत्वात् तस्य विशेष्य तद्विषयितायां विशेष्यदलं भवितुं नार्हति तथापि अत्र अयं विशेषो भवति यतो जलव्यापक वन्यभावकालीन जले वन्यभाव व्याप्य व्याप्यत्वं विशेषणमस्ति इत्थञ्च केवलं जलव्यापक वन्यभावकालीन जलवद्रतः नात्र बाधः अपि तु व्याप्य व्याप्यं यतो जलव्यापक वन्यभावकालीन जलं तद्वद्रतः बाधः इत्थञ्च वन्यभाव व्याप्य व्याप्यत्व विशेषित जलव्यापक वन्यभावकालीन जलवद्रते अधुना अतिव्याप्तिः दातुं शक्यते बाधरूपत्वादेव अत्र सत्यन्तदलम् आयाति एतादृश वन्यभाव व्याप्य व्याप्य जलव्यापक वन्यभावकालीन जलवद्रतत्वावच्छिन्न निरूपकता विषयिताशालि निश्चयाव्यवहितोत्तर अनुमितित्व व्यापको भवति पक्षधर्मिक साध्य वैशिष्ट्यावगाहित्वाभावः स च अभावः विरोधि विषयता प्रयुक्तः इति
विशेष्यदलमपि अत्र आयाति कथम् आयाति इत्युक्ते अत्र विशेष्यदले प्रथम यद्धर्मपदेन गृह्यते वन्यभावव्याप्यवद्रथत्वं तादृशवन्यभावव्याप्यवद्रथत्वावच्छिन्ननिरूपकताकविषयिताशार् निश्चयाव्यवहितोत्तर अनुमितित्वव्यापको भवति पक्षधर्मिकसाध्यवैशिष्ट्यावगाहित्वाभावः विरोधिविषयिता प्रयुक्तः तद्रूपं वन्यभावव्याप्यवद्रथत्वं तदवच्छिन्ननिरूपकताकविषयित्वा अवच्छिन्ना अनुमितिनिष्ठा जन्यता इत्युक्ते ह्रदः वन्यभावव्याप्यवानित्याकारकानुमितिनिष्ठा जन्यता तादृशजन्यतानिरूपिताया जनकता इत्युक्ते ह्रदः वन्यभावव्याप्यव्याप्यवानित्याकारकनिश्चयनिष्ठा एवमेव अधिकन्त्वित्यादिन्यायेन ह्रदः वन्यभावव्याप्यव्याप्य जलव्यापकवन्यभावकालीनजलवान् इत्याकारकनिश्चयनिष्ठा भवति जनकता तादृशजनकता अवच्छेदकत्वमस्ति वन्यभावव्याप्यव्याप्य जलव्यापकवन्यभावकालीनजलवद्रथत्वावच्छिन्ननिरूपकताकविषयितायाम् इत्यञ्च अस्यां बाधविषयितायां विशेष्यदलं सत्यन्तदलं च आयातम्